श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। बृहदीर्नो न सक्वरीः सक्वरीरिमम् इमै यज्ञमवन्तु अवन्तु नः नो घृताजीः घृताजीरिति घृताजीः सुवर्वती सुदुघाः सुवर्वतीति सुमहावतीः सुदुघानः सुदुघेति सुदुघाः नः पयस्वती पयस्वती दिशां देवी देव्यवतु अवतु नः नो घृताजीः घृताजीति घृताजीः त्वं गोपाः गोपाः पुरयेता गोपानि गोपाः पुरयेतोत पुरयेतेति पुरः एता उत पश्चात् बृहस्पते बृहस्पते याम्याः यन्धि वाचमिति वाचम् ऊर्ध्वा दिशानो रन्तिः रन्तिराशाः आसौषधीनाम् ओषधीनाम् संवत्सरेण सविता संवत्सरेणेति संवत्सरेण सविता नः नो अह्नामित्यह्नाम् रेवत्साम सामादिच्छन्दाः अधिच्छन्दा इत्यदिच्छन्दाः उछन्दः छन्दो जातशत्रुः अजातशत्रुस्योना अजातशत्रुरित्यजातशत्रुः स्योनानः नो अस्तु अस्त्वित्यस्तु स्तोमत्रयस्त्रिगुंशे भुवनस्य स्तोमत्रयस्त्रिगुंश इति स्तोमत्रयस्त्रिगुंशे भुवनस्य पत्नी विवस्वद्वाते अभि विवस्वद्वात इति विवस्वते वाते अभिनः नो गृणाहीति गृणाहि घृतवती सवितः घृतवतीति घृतवतीः सवितराधिपत्यैः आधिपत्यैः पयस्वती आधिपत्यैरित्याधिपत्यैः पयस्वती रन्तिराशाः आशानः नो अस्तु अस्त्वित्यस्तु ध्रुवा दिशां विष्णुपत्न्यघोरा विष्णुपत्नीति विष्णुपत्नी अघोरास्य अस्यैशाना ईशाना सहसो या मनोतेति मनोता बृहस्पतिर्मादरिष्वोत उत वायुः सन्धुवाना वाताः सन्धुवाना इति सन्धुवानाः वाता अभिनः नो गृणन्ति गृणन्तो विष्टम्भो दिवः विष्टम्भ इति विस्तम्भः दिवो धरुणः पृथिव्या अस्येशाना ईशाना जगतो विष्णुपत्नीति विष्णुपत्नी विश्वव्यजा इषयन्ति विश्वव्यजा इति विश्वव्यजाः इषयन्ति सुभूतिः शिवा सुभूतिरिति सुभूतिः शिवानः नो अस्त्वदितिः अदितिरुपस्थे उपस्थ इत्युपस्थे वैश्वानरो नः न ऊत्या पृष्टो दिव्यणु अनुनः नोऽद्य अद्यानुमतिः अनुमतिरित्यनुमतिः अनुमते त्वम् अनुमत इत्यनुमते त्वम् कयानः नश्चित्रः चित्र भुवत्कः को अद्य युङ्गे इति युङ्गे नमस्ते ते रुद्रमन्यवे मन्यव उतो ते उतो इत्युतो विषवे नमः
नम इति नमः नमस्ते ते अस्तु अस्तु धन्वने धन्वने बाहुभ्याम् बाहुभ्यामुद बाहुभ्यामिति बाहुभ्याम् उदरे ते नमः नम इति नमः याते इषुः इषुः शिवदमा शिवदमा शिवम् शिवदमेति शिवदमा शिवम् बभूव बभूवते हे धनुः धनुरिति धनुः शिवा शरव्या शरव्याय या तव तव दया तया नः नो रुद्र रुद्रमृडय मृडयेति मृडय याते ते रुद्र रुद्र शिवा शिवा तनोः तनोरघोरा अघोरा पापकाशिनी अपापकाशिनीत्यपापकाशिनी तया नः नस्तनुवा तनुवा शन्तमया शन्तमया गिरिशन्त शन्तमयेति शन्तमया गिरिशन्ताभि गिरिशन्तेति गिरिशन्त अभिजागशीः जागशीहीति जागशीः याविषम् इषम् गिरिशन्त गिरिशन्त हस्ते गिरिशन्तेति गिरिशन्त हस्ते बिभर्षि बिभर्ष्यस्तवे अस्तव इत्यस्तवे शिवाङ्गिरित्र गिरित्रताम् गिरित्रेति गिरित्र ताम् कुरु कुरु माहिगुंसीः हिगुंसीः पुरुषम् पुरुषम् जगत् जगदिति जगत् शिवेन वचसा वचसा त्वा गिरिश गिरिशाच्छ अच्छा वदामसि वदामसीति वदामसि यथा नः सर्वम् सर्वमिद निजगत् जगदयक्ष्मम् अयक्ष्मकम् सुमनाः सुमना असद सुमना इति सोमनाः असदित्यसद अध्यवोचत् अवोचदधिवक्ता अधिवक्ता प्रथमः अधिवक्तेत्यधिवक्ता प्रथमो दैव्यः दैव्योऽभिषग भिषगिति भिषग अहीगिश्च सर्वान् सर्वाः जम्भयन् जम्भयन् सर्वाः सर्वाश्च यातु धान्यः यातु धान्य इति यातु धान्यः असौ यः यस्ताम्रः ताम्रो अरुणः अरुण उत बभ्रुः बभ्रुः सुमङ्गलः सुमङ्गल इति सुमङ्गलः ये च इमाम् रुद्राः रुद्राभिदः अभिदो दिक्षु दिक्षु श्रिदाः श्रिदाः सहस्रशः सहस्रशो व सहस्रश इति सहस्रशः अवैषाम् येषाम् हेणः हेण ईमहे ईमह इतीमहे असौ यः योऽवसर्पति अवसर्पति नीलग्रीवः अवसर्पतीत्यवसर्पति नीलग्रीवो विलोहितः नीलग्रीव इति नीलग्रीवः विलोहित इति विलोहितः उदैनम् एनम् गोपाः गोपा अदृशन् गोपा इति गोपाः अदृशन्नदृशन् अदृशन्नुदहार्यः उदहार्य इत्युदहार्यः उदैनम् एनम् विश्वा भूतानि भूतानि सह स दृष्टः दृष्टो मृडयादि मृडयादिनः नहिलिनः नमो अस्तु अस्तु नीलग्रीवाय नीलग्रीवाय सहस्राक्षाय नीलग्रीवायेति नीलग्रीवाय सहस्राक्षाय मीढुषे सहस्राक्षायेति सहस्राक्षाय मीढुष इति मीढुषे अधो ये अधो इत्यधो ये अस्य सत्त्वानः सत्त्वानोऽहम् अहम् तेभ्यः तेभ्यो अकरम् नमः नम इति नमः प्रमुञ्च धन्वनः धन्वनस्त्वम् त्वमुभयोः उभयोरात्रियोः आर्तियोर्ज्याम् ज्यामिति ज्याम् याश्च चरे ते हस्ते हस्तगिषवः गिषवः पराताः ता भगवः भगवो भव भगव इति भगवः भवेति वप अवदत्यधनुः अवदत्येत्यवदत्य धनुस्त्वम् त्वगुम् सहस्राक्ष सहस्राक्षशतेषु धे सहस्राक्षेति सहस्राक्ष शतेषु धैति शता इषुधे निशीर्य शल्यानाम् निशीर्येति निशीर्य
शल्यानाम् मुखा शिवः शिवो नः सुमनाः सुमना भव सुमना इति सोमनाः भवेति भव विज्यम् धनुः विज्यमिति वीज्यम् धनुः कपर्दिनः कपर्दिनो विशल्यः विशल्यो बाणवान् विशल्य इति विशल्यः बाणवागुम् उत बाणवानिति बाणवान् उदेत्युत अनेषन्नस्य अस्येषवः ऋषव आभुः आभुरस्य अस्य निषङ्गसिः निषङ्गसिरिति निषङ्गसिः याते ते हेतिः हेतिर्मेढुष्टम मेढुष्टमहस्ते मेढुष्टमेति मेढुः हस्ते बभूव बभूवते ते धनुः धनुरिति धनुः तयास्मान् अस्मान् विश्वदः विश्वदस्त्वम् त्वमयक्ष्मया अयक्ष्मया परिभुज भुजेति भुज नमस्ते ते अस्तु अस्त्वायुधाय आयुधाय अनातताय अनातताय धृष्णवे अनाततायेत्यनातताय धृष्णव इति धृष्णवे उभाभ्यामुत उदते ते नमः नमो बाहुभ्याम् बाहुभ्याम् तव बाहुभ्यामिति बाहुभ्याम् तव धन्वने धन्वन इति धन्वने परिते ते धन्वनः धन्वनो हेतिः हेतिरस्मान् अस्मान् गृणन्तु विश्वदः विश्वद इति विश्वदः अधो यः अधो इत्यथो य इषुधिः इषुधिस्तव इषुधिरिति इषुधिः तवारे आरे अस्मद् अस्मन्नि निधेहि धेहितम् तमिदितम् नमो हिरण्यबाहवे हिरण्यबाहवे सेनान्ये हिरण्यबाहव इति हिरण्यबाहवे सेनान्ये दिशाम् सेनान्य इति सेनान्ये दिशाञ्च च पदये पदये नमः नमो नमः नमो वृक्षेभ्यः वृक्षेभ्यो हरिकेशेभ्यः हरिकेशेभ्यः पशूनाम् हरिकेशेभ्य इति हरिकेशेभ्यः पशूनाम् पतये पतये नमः नमो नमः नमः सस्मिञ्जराय सस्मिञ्जराय त्रिहीमते त्रिहीमते पथीनाम् त्रिहीमत इति त्रिहीमते पथीनाम् पतये पतये नमः नमो नमः नमो बभ्रुषाय बभ्रुषाय विव्याधिने विव्याधिनेन्नाना विव्याधिन इति विव्याधिने अन्नानाम् पतये पतये नमः नमो नमः नमो हरिकेशाय हरिकेशायोपवीतिने हरिकेशायेति हरिकेशाय उपवीतिने पुष्टानाम् उपवीतिन इत्युपवीतिने पुष्टानाम् पतये पतये नमः नमो नमः नमो भवस्य भवस्य हेत्यै हेत्यै जगदाम् जगदाम् पतये पतये नमः नमो नमः नमो रुद्राय रुद्राय ददामिने आददामिने क्षेत्राणाम् आददामिने इत्या तदामिने क्षेत्राणाम् पतये पतये नमः नमो नमः नमः सूताय सूताय अहङ्ग्याय अहङ्ग्याय वनानाम् वनानाम् पतये पतये नमः नमो नमः नमो रोहिताय रोहिताय स्थपदये स्थपदये वृक्षाणाम् वृक्षाणाम् पतये पतये नमः नमो नमः नमो मन्त्रिणे मन्त्रिणे वाणिजाय वाणिजाय कक्षाणाम् कक्षाणाम् पतये पतये नमः नमो नमः नमो भुवन्तये भुवन्तये वारिवस्कृताय वारिवस्कृताय औषधीनाम् वारिवस्कृतायेति वारिवः कृताय ओषधीनाम् पतये पतये नमः नमो नमः नम उच्चैर्घोषाय उच्चैर्घोषाय क्रन्दयते उच्चैर्घोषायेत्युच्चैः घोषाय
आक्रन्दयते पत्नीनाम् आक्रन्दयत इत्याक्रन्दयते पत्नीनाम् पदये पदये नमः नमो नमः नमः कृत्स्नवीताय कृत्स्नवीताय धावते कृत्स्नवीतायेति कृत्स्नवीताय धावते सत्त्वनाम् सत्त्वनाम् पदये पदये नमः नम इति नमः नमः सहमानाय सहमानाय निव्याधिने निव्याधिन आव्याधिनीनाम् निव्याधिन इति निव्याधिने आव्याधिनीनाम् पदये आव्याधिनीनामित्याव्याधिनीनाम् पदये नमः नमो नमः नमः प्रगुभाय प्रगुभाय निषङ्गिणे निषङ्गिणे सेनानाम् निषङ्गिण इति निषङ्गिणे सेनानाम् पदये पदये नमः नमो नमः नमो निषङ्गिणे निषङ्गिण विशुधिमते निषङ्गिण इति निषङ्गिणे विशुधिमते तस्कराणाम् विशुधिमत इति शुधिमते तस्कराणाम् पदये पदये नमः नमो नमः नमो वञ्चते वञ्चते परिवञ्चते परिवञ्चते स्थायूनाम् परिवञ्चत इति परिवञ्चते स्थायूनाम् पदये पदये नमः नमो नमः नमो निचेरवे निचेरवे परिचराय निचेरव इति निचेरवे परिचरायारण्यानाम् परिचरायेति परिचराय अरण्यानाम् पदये पदये नमः नमो नमः नमः श्रीकाविभ्यः श्रीकाविभ्यो निधागुंसभ्यः श्रीकाविभ्य इति श्रीकाविभ्यः निधागुंसभ्यो पुष्कताम् निधागुंसभ्य इति निधागुंसदेभ्यः पुष्कताम् पदये पदये नमः नमो नमः नमो सिमद्भ्यः असिमद्भ्यो नक्तम् असिमद्भ्य इत्यसिमदेभ्यः नक्तम् चरद्भ्यः चरद्भ्यः प्रकृन्दानाम् चरद्भ्य इति चरदेभ्यः प्रकृन्दानाम् पदये प्रकृन्दानामिति प्रकृन्दानाम् पदये नमः नमो नमः नम उष्णीषिणे उष्णीषिणे गिरिचराय गिरिचराय कुलुञ्जानाः गिरिचरायेति गिरिचराय कुलुञ्जानाम् पदये पदये नमः नमो नमः नम इषुमद्भ्यः इषुमद्भ्यो धन्वाविभ्यः इषुमद्भ्य इति इषुमदेभ्यः धन्वाविभ्यश्च धन्वाविभ्य इति धन्वाविभ्यः सवः भो नमः नमो नमः नम आदन्वाणेभ्यः आदन्वाणेभ्यः प्रतिदधानेभ्यः आदन्वाणेभ्य इत्यादन्वाणेभ्यः प्रतिदधानेभ्यश्च प्रतिदधानेभ्य इति प्रतिदधानेभ्यः सवः वो नमः नमो नमः नम आयच्छद्भ्यः आयच्छद्भ्यो विसृजद्भ्यः आयच्छद्भ्य इत्यायच्छदेभ्यः विसृजद्भ्यश्च विसृजद्भ्य इति विसृजदेभ्यः सवः वो नमः नमो नमः नमोऽस्यद्भ्यः अस्यद्भ्यो विद्यद्भ्यः अस्यद्भ्य इत्यस्यदेभ्यः विद्यद्भ्यश्च विद्यद्भ्य इति विद्यदेभ्यः सवः वो नमः नमो नमः नम आसीनेभ्यः आसीनेभ्यः शयानेभ्यः शयानेभ्यश्च सवः वो नमः नमो नमः नमः स्वपद्भ्यः स्वपद्भ्यो जाग्रद्भ्यः स्वपद्भ्य इति स्वपदेभ्यः जाग्रद्भ्यश्च जाग्रद्भ्य इति जाग्रदेभ्यः सवः वो नमः नमो नमः नमस्तिष्ठद्भ्यः तिष्ठद्भ्यो धावद्भ्यः तिष्ठद्भ्य इति तिष्ठदेभ्यः धावद्भ्यश्च धावद्भ्य इति धावदेभ्यः सवः वो नमः नमो नमः नमः सभाभ्यः सभाभ्यः सभापतिभ्यः सभापतिभ्यश्च सभापतिभ्य इति सभापतिभ्यः सवः वो नमः नमो नमः नमो अश्वेभ्यः अश्वेभ्यो अश्वपतिभ्यः अश्वपतिभ्यश्च अश्वपतिभ्य इत्यश्वपतिभ्यः सवः वो नमः नम इति नमः नम आव्याधिनीभ्यः आव्याधिनीभ्यो विविध्यन्तेभ्यः आव्याधिनीभ्य इत्याव्याधिनीभ्यः
विविध्यन्तेभ्यश्च विविध्यन्तेभ्य इति विविध्यन्तेभ्यः च वः ओ नमः नमो नमः नमो उगणाभ्यः उगणाभ्यस्त्रिगुंहतेभ्यः त्रिगुंहतेभ्यश्च च वः ओ नमः नमो नमः नमो गृत्सेभ्यः गृत्सेभ्यो गृत्सपदिभ्यः गृत्सपदिभ्यश्च गृत्सपदिभ्य इति गृत्सपदिभ्यः च वः ओ नमः नमो नमः नमो व्रातेभ्यः व्रातेभ्यो व्रातपदिभ्यः व्रातपदिभ्यश्च व्रातपदिभ्य इति व्रातपदिभ्यः च वः ओ नमः नमो नमः नमो गणेभ्यः गणेभ्यो गणपतिभ्यः गणपतिभ्यश्च गणपतिभ्य इति गणपतिभ्यः च वः ओ नमः नमो नमः नमो विरूपेभ्यः विरूपेभ्यो विश्वरूपेभ्यः विरूपेभ्य इति विरूपेभ्यः विश्वरूपेभ्यश्च विश्वरूपेभ्य इति विश्वरूपेभ्यः च वः ओ नमः नमो नमः नमो महद्भ्यः महद्भ्यः क्षुल्लकेभ्यः महद्भ्य इति महदेभ्यः क्षुल्लकेभ्यश्च च वः ओ नमः नमो नमः नमो रथिभ्यः रथिभ्यो रथेभ्यः रथिभ्य इति रथिभ्यः रथेभ्यश्च च वः ओ नमः नमो नमः नमो रथेभ्यः रथेभ्यो रथपतिभ्यः रथपतिभ्यश्च रथपतिभ्य इति रथपतिभ्यः च वः ओ नमः नमो नमः नमः सेनाभ्यः सेनाभ्यः सेनानिभ्यः सेनानिभ्यश्च सेनानिभ्य इति सेनानिभ्यः च वः ओ नमः नमो नमः नमः क्षत्रुभ्यः क्षत्रुभ्यः सङ्ग्रहेतृभ्यः क्षत्रुभ्य इति क्षत्रेभ्यः सङ्ग्रहेतृभ्यश्च सङ्ग्रहेतृभ्य इति सङ्ग्रहेतृभ्यः च वः ओ नमः नमो नमः नमस्तक्षभ्यः तक्षभ्यो रथकारेभ्यः तक्षभ्य इति तक्षभ्यः रथकारेभ्यश्च रथकारेभ्य इति रथकारेभ्यः च वः ओ नमः नमो नमः नमः कुलालेभ्यः कुलालेभ्यः कर्मालेभ्यः कर्मालेभ्यश्च च वः ओ नमः नमो नमः नमः पुञ्जिष्टेभ्यः पुञ्जिष्टेभ्यो निषादेभ्यः निषादेभ्यश्च च वः ओ नमः नमो नमः नमः यशुकृद्भ्यः यशुकृद्भ्यो धन्वकृद्भ्यः यशुकृद्भ्य इति यशुकृतेभ्यः धन्वकृद्भ्यश्च धन्वकृद्भ्य इति धन्वकृतेभ्यः च वः ओ नमः नमो नमः नमो मृगयुभ्यः मृगयुभ्यः स्वनिभ्यः मृगयुभ्य इति मृगयुभ्यः स्वनिभ्यश्च स्वनिभ्य इति स्वनिभ्यः च वः ओ नमः नमो नमः नमः स्वभ्यः स्वभ्यः स्वपदिभ्यः स्वभ्य इति स्वभ्यः स्वपदिभ्यश्च स्वपदिभ्य इति स्वपदिभ्यः च वः ओ नमः नमः इति नमः नमो भवाय भवाय च रुद्राय रुद्राय च नमः नमः सर्वाय सर्वाय च पशुपतये पशुपतये च पशुपतये इति पशुपतये च नमः नमो नीलग्रीवाय नीलग्रीवाय च नीलग्रीवायेति नीलग्रीवाय शितिकण्ठाय शितिकण्ठाय च शितिकण्ठायेति शितिकण्ठाय च नमः नमः कवर्दिने कवर्दिने च संयुक्तकेशाय युक्तकेशाय च युक्तकेशायेति व्युक्तकेशाय च नमः नमः सहस्राक्षाय सहस्राक्षाय च सहस्राक्षायेति सहस्राक्षाय च शतधन्वने शतधन्वने च शतधन्वन इति शतधन्वने च नमः नमो गिरिशाय गिरिशाय च शिपिविष्टाय शिपिविष्टाय च शिपिविष्टायेति शिपिविष्टाय च नमः नमो मेढुष्टमाय मेढुष्टमाय च
मेढुष्टमायेति मेढोतमाय चेषुमदे इषुमदे च इषुमद इतीषुमदे च नमः नमो ह्रस्वाय ह्रस्वाय च वामनाय वामनाय च नमः नमो बृहदे बृहदे च वर्षीयसे वर्षीयसे च नमः नमो वृद्धाय वृद्धाय च संवृद्धने संवृद्धने च संवृद्धन इति संवृद्धने च नमः नमो अग्र्याय अग्र्याय च प्रथमाय प्रथमाय च नमः नम आशवे आशवे च साजिराय अजिराय च नमः नमः शीघ्रियाय शीघ्रियाय च शीभ्याय शीभ्याय च नमः नम ऊर्म्याय ऊर्म्याय च अवस्वन्याय अवस्वन्याय च अवस्वन्यायेत्यवस्वन्याय च नमः नमः स्रोतस्याय स्रोतस्याय च द्वीप्याय द्वीप्याय च चेति च नमो ज्येष्ठाय ज्येष्ठाय च कनिष्ठाय कनिष्ठाय च नमः नमः पूर्वजाय पूर्वजाय च पूर्वजायेति पूर्वजाय चापरजाय अपरजाय च अपरजायेत्यपरजाय च नमः नमो मध्यमाय मध्यमाय च अपगल्भाय अपगल्भाय च अपगल्भायेत्यपगल्भाय च नमः नमो जघन्याय जघन्याय च बुद्धियाय बुद्धियाय च नमः नमः सोभ्याय सोभ्याय च प्रतिसर्याय प्रतिसर्याय च प्रतिसर्यायेति प्रतिसर्याय च नमः नमो याम्याय याम्याय च क्षेम्याय क्षेम्याय च नमः नमो उर्वर्याय उर्वर्याय च खल्याय खल्याय च नमः नमः श्लोक्याय श्लोक्याय च अवसान्याय अवसान्याय च अवसान्यायेत्यवसान्याय च नमः नमो वन्याय वन्याय च कक्ष्याय कक्ष्याय च नमः नमः श्रवाय श्रवाय च प्रतिश्रवाय प्रतिश्रवाय च प्रतिश्रवायेति प्रतिश्रवाय च नमः नमः आशुषेणाय आशुषेणाय च आशुषेणायेत्याशुसेनाय आशुरथाय आशुरथाय च आशुरथायेत्याशुरथाय च नमः नमः शूराय शूराय च चापभिन्दते अपभिन्दते च अपभिन्दत इत्यवभिन्दते च नमः नमो वर्मिणे वर्मिणे च वरूथिने वरूथिने च नमः नमो बिल्मिने बिल्मिने च कवचिने कवचिने च नमः नमः श्रुताय श्रुताय च श्रुतसेनाय श्रुतसेनाय च श्रुतसेनायेति श्रुतसेनाय चेति च नमो दुन्दुभ्याय दुन्दुभ्याय च आहनन्याय आहनन्याय च आहनन्यायेत्याहनन्याय च नमः नमो धिष्णवे धिष्णवे च प्रमृषाय प्रमृषाय च प्रमृषायेति प्रमृषाय च नमः नमो दूताय दूताय च प्रहिताय प्रहिताय च प्रहितायेति प्रहिताय च नमः नमो निषङ्गिणे निषङ्गिणे च निषङ्गिण इति निषङ्गिणे षुधिमते षुधिमते च षुधिमत इति षुधिमते च नमः नमस्तीक्ष्णेषवे तीक्ष्णेषवे च तीक्ष्णेषव इति तीक्ष्णेषवे चायुधिने
आयुधिने च नमः नमः स्वायुधाय स्वायुधाय च स्वायुधायेति सु आयुधाय च सुधन्वने सुधन्वने च सुधन्वन इति सुधन्वने च नमः नमः श्रुत्याय श्रुत्याय च पथ्याय पथ्याय च नमः नमः काट्याय काट्याय च नीप्याय नीप्याय च नमः नमः सूद्याय सूद्याय च सरस्याय सरस्याय च नमः नमो नाद्याय नाद्याय च वैशन्ताय वैशन्ताय च नमः नमः कूप्याय कूप्याय च वट्याय अवट्याय च नमः नमो वर्ष्याय वर्ष्याय च वर्ष्याय अवर्ष्याय च नमः नमो मेघ्याय मेघ्याय च विद्युत्याय विद्युत्याय च विद्युत्यायेति विद्युत्याय च नमः नम ईध्रियाय ईध्रियाय च आदप्याय आदप्याय च आदप्यायेत्यादप्याय च नमः नमो वात्याय वात्याय च रेष्म्याय रेष्म्याय च नमः नमो वास्तव्याय वास्तव्याय च वास्तुपाय वास्तुपाय च वास्तुपायेति वास्तुपाय चेति च नमः सोमाय सोमाय च रुद्राय रुद्राय च नमः नमस्ताम्राय ताम्राय च चारुणाय अरुणाय च नमः नमः शङ्गाय शङ्गाय च पशुपतये पशुपतये च पशुपतये इति पशुपतये नमः नमो उग्राय उग्राय च भीमाय भीमाय च नमः नमो अग्रे वधाय अग्रे वधाय च अग्रे वधायेत्यग्रे वधाय दूरे वधाय दूरे वधाय च दूरे वधायेति दूरे वधाय च नमः नमो हन्द्रे हन्द्रे च हनीयसे हनीयसे च नमः नमो वृक्षेभ्यः वृक्षेभ्यो हरिकेशेभ्यः हरिकेशेभ्यो नमः हरिकेशेभ्यैति हरिकेशेभ्यः नमस्ताराय ताराय नमः नमः शम्भवे शम्भवे च शम्भव इति शम्भवे मयो भवे मयो भवे च मयो भव इति मयः भवे च नमः नमः शङ्कराय शङ्कराय च शङ्करायेति शङ्कराय च मयस्कराय मयस्कराय च मयस्करायेति मयः कराय च नमः नमः शिवाय शिवाय च शिवतराय शिवतराय च शिवतरायेति शिवतराय च नमः नमस्तीर्थ्याय तीर्थ्याय च जगूल्याय गूल्याय च नमः नमः पार्याय पार्याय च पार्याय पार्याय च नमः नमः प्रतरणाय प्रतरणाय च प्रतरणायेति प्रतरणाय चोत्तरणाय उत्तरणाय च उत्तरणायेत्युत्तरणाय च नमः नमः आचार्याय आचार्याय च आचार्यायेत्याचार्याय चालाद्याय आलाद्याय च आलाद्यायेत्यालाद्याय च नमः नमः षष्ट्याय कष्ट्याय च भेण्याय भेण्याय च नमः नमः सिगत्याय सिगत्याय च प्रवाक्याय प्रवाक्याय च प्रवाक्यायेति प्रवाक्याय चेति च नमः हिरण्याय हिरण्याय च प्रपथ्याय प्रपथ्याय च प्रपथ्यायेति प्रपथ्याय च नमः नमः किगुंशिलाय किगुंशिलाय च क्षयनाय क्षयनाय च नमः नमः कवर्धिने कवर्धिने च पुलस्तये पुलस्तये च नमः नमो गोष्ठ्याय गोष्ठ्याय च गोष्ठ्यायेति गोष्ठ्याय च गृह्याय गृह्याय च नमः नमः तल्प्याय तल्प्याय च गेक्याय गेक्याय च नमः नमः काट्याय काट्याय च कर्परेष्ठाय
गक्वरेष्ठाय च गक्वरेष्ठायेति गक्वरेष्ठाय च नमः नमो हृदयाय हृदयाय च निवेष्ट्याय निवेष्ट्याय च निवेष्ट्यायेति निवेष्ट्याय च नमः नमः पागुंसव्याय पागुंसव्याय च रजस्याय रजस्याय च नमः नमः शुष्काय शुष्काय च हरित्याय हरित्याय च नमः नमो लोप्याय लोप्याय च चोलप्याय उडप्याय च नमः नमः ऊर्व्याय ऊर्व्याय च सूर्याय सूर्याय च नमः नमः पर्ण्याय पर्ण्याय च पर्णशद्याय पर्णशद्याय च पर्णशद्यायेति पर्णशद्याय च नमः नमोपगुरमाणाय अपगुरमाणाय च अपगुरमाणायेत्यपगुरमाणाय चाभिघ्नते अभिघ्नते च अभिघ्नत इत्यभिघ्नते च नमः नम आखिलदे आखिलदे च आखिलद इत्याखिलदे च प्रखिलदे प्रखिलदे च प्रखिलद इति प्रखिलदे च नमः नमो वः वः किरिकेभ्यः किरिकेभ्यो देवानां देवानां हृदयेभ्यः हृदयेभ्यो नमः नमो विक्षीणकेभ्यः विक्षीणकेभ्यो नमः विक्षीणकेभ्य इति विक्षीणकेभ्यः नमो विजिन्वत्केभ्यः विजिन्वत्केभ्यो नमः विजिन्वत्केभ्य इति विजिन्वत्केभ्यः नमः आनिर्हतेभ्यः आनिर्हतेभ्यो नमः आनिर्हतेभ्य इत्यानिर्हतेभ्यः नमः आमीवत्केभ्यः आमीवत्केभ्य इत्यामीवत्केभ्यः हरिः कल्याण निधये निधये श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् No.